नमस्ते मम नाम लिखितः अहम् शिशुहरायां पठामि नमस्ते मम नाम निश्चलः अहम् पञ्चम्यां कक्षायां पठामि इदानीम् अहम् पठामि संस्कृतं गीतं पाठयामि पठामि संस्कृतं नित्यम् पठामि संस्कृतं नित्यम् वदामि संस्कृतं सदा वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय संस्कृतस्य प्रसाराय नैजं सर्वं दधाम्यहम् नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितं विश्वं शान्तिसमन्वितम् उत्तमम् इदानीं भवान् गायतु अस्तु अग्रज पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम् बहु समीचीनं धन्यवादः धन्यवादः